अत्र यदुक्तं हकार हकारे हकारादिषु हकार यकार वकारादिषु एकः अवर्णः योजितः वर्तते सत्यं। केवलं व्यञ्जनं नास्ति, तत्र एकः अकारः अस्ति। सर्वेषु सूत्रेषु अ, एतेषु सूत्रेषु अर्थात् स्वराणां यानि सूत्राणि सन्ति तानि सूत्राणि विहाय व्यञ्जनानां यानि सूत्राणि, तत्र अन्तिमं व्यञ्जनं विहाय अन्यत्र प्रत्येकं व्यञ्जनेषु एकैकः स्वरः अकारः योजितः अस्ति, प्रसृष्टः अस्ति। साधु। इतोपि इतोपि निरीक्षणं कर्तव्यम्। उच्यताम्। एतावत् पर्याप्तं नास्ति। किमस्ति? अत्र चिन्तनस्य आवश्यकता वर्तते। आयोजने किं वैचित्र्यमस्ति, किं वैशिष्ट्यमस्ति? हम्म? ह इति द्विवारं गृहीतम्। हम्म? ह ह इति गृहीतम्। हकारः द्विः गृहीतः। सम्यक्। द्विवारं गृहीतः। हकारः द्विः गृहीतः। सम्यक्। इतोपि? इतोपि आवश्यकम्। उच्यताम्। आयोजनं यः अ आ इ उ इत्यादि यः क्रमः वर्तते, तस्माद् अत्र पार्थक्यम् अस्ति। अत्र कति वर्णाः सन्ति तदपि चिन्त्यताम्। कति न सन्ति? अनुस्वारः नास्ति। तर्हि लिप् नास्ति। अनुस्वारः अनुस्वारं जुहामूलीयं तत् किं अनुस्वारः किं हळ जिह्वामूलीयः उपध्मानीयः ळ। हळवर्णः ततः परं ल्युट् विसर्गः विसर्गः। अपरं लुट्। लुत्। लुतः नास्ति। लुतः हम्म। अन्यः कः नास्ति? दीर्घः हम्म? कस्य दीर्घः नास्ति? अ इ उ स्वराणां रु आ लो अ अ इ इ उ उ अ रु इ उ ऋ येषां दीर्घः नास्ति। दीर्घ स्वरः किं नास्ति इतोपि? हम्म? चन्द्रबिन्दु नैव चन्द्रबिन्दु य तव तव तस् चन्द्रबिन्दुः न पृथक् वर्णः। तव धवलस्य पृष्ठे किन्तु तत्र य एव धवलस्य पृष्ठे यः विद्युत्कन्दः वर्तते, प्रदीपः, तस्य निर्वापनं क्रियते चेत् एवं हा, इदं सम्यक् अस्ति। उत्तमं। हा, अ, उच्यताम्। तत्र उपरि यद् वर्णमाला
सन्ति तत्र य एवम् आसीत् किल। हा सत्यं तेऽपि न सन्ति यवल य व आम् ल इति अ, एते वर्णाः न सन्ति सत्यम् एते न सन्ति हम्म। इतोपि सम्यक् निरीक्षणम् एते न सन्ति एतत् जातं के सन्ति के न सन्ति इति विषये निरीक्षणं जातम् अग्रे उच्यतां किम् इति इतोपि निरीक्षणमस्ति आयोजने क्रमे क्रमविषये चिन्तनं क्रियताम् आम्। व्यञ्जनानां क्रमः भिन्नः अस्ति। तत्र कवर्ग चवर्ग टवर्ग एवम् आसीत्। अत्र मृदुव्यञ्जनानि कठोरव्यञ्जनानि एवम् अस्ति। तत्तु जातं तत्रापि वैशिष्ट्यमस्ति इतोपि किञ्चित् अन्तः मृदुव्यञ्जनानि कठोरव्यञ्जनानि इति तु उल्लिखितमेव इतोपि किञ्चित् द्रष्टव्यम् हम्म किमस्ति अत्र अ, तत्र यथा प्रथम अल्पप्राण तत्पश्चात् महाप्राण एवम् आसीत्। हम्म अत्र अ, महाप्राण सर्वप्रथम अल्पप्राण तत्पश्चात् महाप्राण तथा अल्पप्राण एवम् अस्ति। भवतु अल्पप्राणाः महाप्राणाः अल्पप्राणाः महाप्राणाः इति आयोजनमस्ति सम्यक् तत्र किञ्चित् समस्या अस्ति तद्विषये परन्तु यथा हकारः महाप्राणः वर्तते परन्तु एते अल्पप्राणाः सन्ति एते पुनः महाप्राणाः अल्पप्राणाः महाप्राणाः पुनः अल्पप्राणाः एते अल्पप्राणाः एते महाप्राणाः भवतु एवं वक्तुं शक्यते अग्रे इतोपि आवश्यकम् विचिन्त्योच्यताम् हम्म? अत्र अस्माभिः वर्गाणां प्रथमाः वर्गाणां द्वितीयाः वर्गाणां तृतीयाः वर्गाणां चतुर्थाः वर्गाणां पञ्चमाः इति उक्तं किल एतदपि द्रष्टव्यमस्ति अत्र यद्यदस्ति अल्पप्राणमहाप्राणादिकं वर्गप्रथमद्वितीयतृतीयादिकं वर्गाः उच्चारणस्थानम् अन्तस्थः ऊष्माणः इति सर्वम् अत्र किञ्चित् चिन्तयितुं शक्यते ऊष्मः ऊष्मः अन्ते अस्ति। ऊष्माणः ऊष्मन् शब्दः वर्तते उष्मन् उष्मा उष् उष्माणौ उष्माणः भवतु तर्हि उष्माणः अन्ते सन्ति सम्यक् भवतु एतत्तु आयोजनविषये उच् वर्तते उच् तस्मात् अत्र लिखामि स्थानस्य अल्पता उच्चारणस्थानस्य अपि विभागः अस्ति। कथम् तत्र कण्ठ तत्पश्चात् मूर्धा तालु एवम् आसीत्। अत्र किमपि तथा नास्ति। तथा नास्ति सम्यक् अतः वर्णमालायाम् उच्चारणस्थानम् उच्चारणानुसारम् आयोजनं न अत्र नास्ति उच्चारणानुसारम् आयोजनम् अत्र नास्ति इति वक्तुं शक्यते सम्यक् किञ्चिदस्ति परन्तु सर्वं नास्ति उच्चारणानुसारम् इत्यत्र उच्चारणस्थानानुसारम् आयोजनं नास्ति भवतु अग्रे
न दृश्यते। योगात्मचैतन्यः। निरीक्षणं सूक्ष्मेक्षिकया यथा अत्र एते अन्तस्थाः सन्ति इति उक्तमेव। ततः परं मृद्व्यञ्जनानि कठोरव्यञ्जनानि अल्पप्राणा महाप्राणा उष्माणः अन्ते। यथा उष्माणः अन्ते सन्ति तद्वत् अत्र अहं किञ्चित् सौकर्यार्थं किञ्चित् अत्र परिवर्तनं करोमि। तर्हि अहं सामान्यतः स्वयम् उत्तरं न ददामि, उत्तरम् आनयामि। तदर्थं किञ्चित् अहम् अत्र परिवर्तनं करोमि। अहम् अत्र एतेषां त्यागं करोमि। तर्हि एवं रूपेण त्यागं कृत्वा पश्यन्तु, ततः परं विभागस्य चिन्तनं कुर्वन्तु, तेन सौकर्यं स्यात्। किमपि लभ्यते वा वदन्तु। अधुना एवं यः विभागः मया प्रदर्श्यते तत्र किमपि ग्रहणयोग्यं वचनयोग्यं किमपि अस्ति वा वदत। यथा तत्र कवर्ग पवर्ग एवं विभागः अस्ति अत्र नास्ति। इदं दृष्ट्वा अयं यः क्रमः वर्तते किं वैशिष्ट्यम् अत्र अधुना किञ्चित् सरलं न वा तदेव अस्ति। केवलं मया अधिकं यदासीत् तत् निष्कासितम्। अधुना क्रमः कीदृशः अयम् सर्वप्रथम अन्तस्थाः सन्ति। अन्तस्थाः एते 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 के सन्ति एते एते पंचम मृदुव्यञ्जनानि पंचम तज्जातं वर्ग तदुक्तं पंचम हाँ, पञ्चमवर्ग पंचम वर्ग वर्गपञ्चमाः मया पंचम मया उक्तं किल वर्गपञ्चमाः पञ्चमः वर्गपञ्चमाः ततः परं वर्ग चतुर्थाः ततः परं त्रयः वर्गतृतीयः तृतीयः ततः परं द्वितीयः वर्गद्वितीयः वर्गद्वितीयाः ततः परं वर्ग वर्गप्रथमः प्रथमः वर्गप्रथमाः वर्णाः सन्ति। अन्ते ऊष्माणाः सन्ति। समाप्तम् अस्ति न वा अस्ति। एवं एवमस्ति इति इति अत्र निरीक्षणम्। हकारः वारद्वयम् अत्रापि हकारः अत्रापि हकारः एवं किल। तर्हि इदं त्यजामः। तर्हि उत्तरं तु भवद्भिरेव देयं तस्मात् भवतु। अत्र इदम् अत्र चिन्तनीयम् अस्ति यदुक्तं हकारात् परम् अकारः यकारात् परं। तर्हि अत्र एवं चिन्त्यताम् ह अ इति अस्ति। ततः परं य अ व अ र अ इति कृतमस्ति। यदि इदं न क्रियते तर्हि अ, किं चिन्तनं भवेत् किम् उच्चारणं भवेत्। यदि स्वरः नास्ति मध्ये अकारः नास्ति तर्हि एवं रूपेण भवेन्न वा अवगम्यते। किम् अहं वदामि यदि अत्र अकारः न प्रश्लिष्टः तर्हि अकारः नास्ति साक्षात् यकारः साक्षात् वकारः साक्षात् रेफः साक्षात् ततः परम् अन्ते टकारः तर्हि एतेषां योजनं यदि क्रियते तर्हि ह्वृट् इति किमपि भवेत् अवगम्यते। तर्हि तत् अतिक्लिष्टं भवेत्। अस्य उच्चारणम् अतिक्लिष्टं भवेत्। उच्चारणं क्लिष्टं भवेत्। किम् अत्र अन्तः वर्तते इति स्पष्टं न स्यात्। तदर्थम् उच्चारणसौकर्याय अकारः आनीतः। अकारस्य आनयनं कस्मै प्रयोजनाय अ, हका हकारादिषु यः अकारः दृश्यते सः तु
उच्चारणार्थः उच्चारणार्थ इति उच्चारणसौकर्याय उच्चारणमेव प्रयोजनं सुकरम् उच्चारणं यथा स्यात् तदर्थम् अयम् अत्र अकारः योजितः वर्तते परन्तु कश्चित् वदेत् मान्याः अकारः मास्तु इकारः अस्तु भवतु इकारः अस्तु तर्हि अधुना इदं त्यज्यताम् इकारः इकारः आनीयताम् तर्हि का दशा स्यात् तर्हि अधुना पठन्तु किं भवेत् इदम् यदि इकारः स्यात् हा? तर्हि हि इ वि रि हि विरिट् किमिदं सम्यक् भाति हम्म? अथवा उकारः अस्तु हुयुवुरुट् एवं सूत्रं भविष्यति किमिदं सम्यक् स्यात् तस्मात् सौकर्याय अथवा हा याका यदि आकारान् हायावाराट् किं तेन एवं प्रयासेन कः अधिकः लाभः वर्तते कः विशिष्टः लाभः वर्तते केवलम् अकारः यदि अस्ति तर्हि का क्षतिः वर्तते तस्मात् अत्र इदं चिन्तनीयमस्ति अकारः उच्चारणसौकर्यार्थः वर्तते अन्यैः स्वरैः तथा उच्चारणसौकर्यं न भवेत् न का कोऽपि अधिकः लाभः भवेत् तस्मात् अत्र अकारः स्थापितः अपरा एका युक्तिः वर्तते सर्वत्र अवर्णः प्रथमवर्णः वर्तते अत्रापि वर्तते अस्माकं नैसर्गिकः यः क्रमः वर्तते अ आ इ उ इत्यत्र तत्रापि अकारः प्रथमः अस्ति यदि अकारं गृहीत्वैव भवतां कार्यं सिद्ध्यति तर्हि पुनः अग्रिम प्रथम तदस्ति किल प्रथमातिक्रमे मानाभावः इति कदाचित् श्रुतं स्यात् प्रथमातिक्रमे मानाभावः इति एकं वचनमस्ति प्रथमं यद् उपस्थितं भवति प्रथमः यः विकल्पः आयाति तस्य त्यागे तस्य अतिक्रमं कृत्वा अग्रिमविकल्पः ग्राह्यः तत्र किमपि प्रमाणम् आवश्यकम् यदि प्रमाणं नास्ति तर्हि प्रथमस्य अतिक्रमः न कर्तव्यः कथमिति चेत् कश्चित् जनः आपणं गतः आपणे तेन आम्राणि क्रेतव्यानि सन्ति मधुराणि आम्राणि क्रेतव्यानि सन्ति गत्वा प्रथमे एव आपणे सम्यक् तेन यथा इष्टानि तथैव आम्राणि उपलब्धानि तर्हि तद् आपणं त्यक्त्वा सः अपरत्र किमर्थं गच्छेत् किमत्र कारणं तस्मात् प्रथमातिक्रमे मानाभावः यदिष्टं तद्यदि प्रथमेनैव लभ्यते तर्हि अग्रे किमर्थं गम्यते कुतः गम्यते प्रयोजनं वा उच्यतां कारणं वा उच्यतां तस्मात् प्रथमातिक्रमे मानाभावः तद्वदत्र अकारेणैव यदि कार्यं सिद्ध्यति सर्वाणि कार्याणि सिद्धानि तर्हि इतोपि अग्रे गमने न किमपि मानं न किमपि प्रमाणं न कापि युक्तिः इत्यपि अत्र वक्तुं शक्यं भवतु तर्हि एतानि सन्ति माहेश्वरसूत्राणि एतानि माहेश्वरसूत्राणि हकार किमर्थं माहेश्वरसूत्राणां कार्यं किम् इति विषये अग्रे स्पष्टीकरिष्यते अद्य एतावता वयं विरामं करिष्यामः तर्हि एतानि माहेश्वरसूत्राणि सन्ति हकारादिषु अकारः उच्चारणार्थः वर्तते केचित् वदन्ति अत्र यः लण् अस्ति तन्मध्ये यः अकारः सः तु उच्चारणार्थः नास्ति तत्र मतभेदाः सन्ति परन्तु लण् मध्ये त्वित् संज्ञकः इति क्वचित् लिखितमस्ति इति एवं रूपेण अत्र किञ्चित् वैचित्र्यं द्रष्टव्यम् अत्र इतोपि एकं निरीक्षणं वक्तव्यम् आसीत् अयं यः अत्र नकारः वर्तते सः वारद्वयम् अस्ति अन्तिमं यद् व्यञ्जनम् अस्ति तत्र अयं यः नकारः सः वारद्वयम् अस्ति यथा हकारः वारद्वयम् अस्ति तद्वत् णकारः अपि वारद्वयम् अस्ति अत्र नकारः अन्ते वारद्वयम् अस्ति मध्ये पुनः एकवारं तस्मात् यदि एवं पश्यामः तर्हि नकारः त्रिवारम् अस्ति इत्यपि वक्तुं शक्यते परन्तु अन्तिमव्यञ्जनानाम् एतेषां व्यञ्जनानां भिन्नं प्रयोजनमस्ति अन्येषां भिन्नं प्रयोजनमस्ति तस्मात् अयम् अन्ते स्थितः णकारः वारद्वयम् अस्ति इति अपि एकं निरीक्षणम् अत्र आवश्यकं वर्तते इति एवं रूपेण एतद्विषये वैशिष्ट्यानि यानि सन्ति तानि एतानि वैशिष्ट्यानि बोद्धव्यानि
कश्चित् प्रश्नोऽस्ति वा? एवं यदि तत्र उच्यते तर्हि क अपि द्विवारम् अस्ति। कुत्र अस्ति भो? अयं सत्यम्, अत्र एकवारम् अस्ति। तत्र यत् अन्तिमं व्यञ्जनं तत् पपय। वारद्वयं भवेत्। अन्तिमं व्यञ्जनं प्रायः वारद्वयं भवेत्। इदमपि अस्ति, इदमपि अस्ति। चकारः अत्र वर्तते, चकारः अत्र वर्तते, परन्तु अन्तिमव्यञ्जनस्य तुलना न कर्तव्या। तस्मात् उक्तम् अस्य चिन्ता न कर्तव्या अन्ते वारद्वयम् आगतम् अथवा मध्ये वारद्वयम् आगतम्। अन्ते अन्ते भिन्नप्रयोजनाय अस्ति, मध्ये भिन्नप्रयोजनाय अस्ति। तस्मात् मध्ये वारद्वयं हकारः एव आगतः, अन्यः कोऽपि वर्णः नास्ति। अन्ते णकारः एव वारद्वयम् आगतः, अन्यः कोऽपि वर्णः वारद्वयम् अन्ते नास्ति इत्यपि एकम् अत्र अवधेयमस्ति। अस्य नकारस्यापि तत्र एतत् निरीक्षणस्य अग्रे किमपि प्रयोजनमस्ति अनेन। तस्मात् इदमपि निरीक्षणं कर्तव्यमस्ति। हकारः वारद्वयमस्ति, इदमपि तत्र लक्षणीयमस्ति, परिलक्षणीयमस्ति। तेनापि अत्र अग्रे कार्ये किमपि चिन्तनीयं भवति। तस्मात् एतानि निरीक्षणानि आवश्यकानि सन्ति। इतोपि कश्चित् किमपि वक्तुम् इच्छति वा? तत्र चन्द्रबिन्दोः विषये तद् किं तद् तत्र तद् अधुना न प्रष्टव्यं। यदा स विषयः क्रमेण आगमिष्यति तदा एव प्रष्टव्यं। चन्द्रबिन्दुविषये अधुना न कोऽपि प्रश्नः भवेत्। तस्य एव उचिते काले चिन्तनं भविष्यति। सः पृथक् वर्णः नास्ति, चन्द्रबिन्दुः न पृथक् वर्णः इत्येव अधुना अवधेयम्। एव अन्यत् किमपि अस्ति वा? हरि ओम्। नास्ति। नास्ति। नास्ति।